श्री गुरुभ्यो नमः हरिः ओम। देव देवोत्तम देवता सार्वभौम अखिलांड कोटि ब्रह्मांड नायक ऋषिगण वंद्य सच्चिदानंदात्मन यजुर्वेद प्रिय यजुर्वेद देवां अवतारय हरिः ओम। ईशावाश्यमिदगुं सर्वं जत्किंच जगत्यां जगत तेन त्यक्तेन भुञ्जीथा माग्रिधः कश्य सिद्धनम् कुर्वन्नेवेह कर्माणि जिजि विशेच्छतगुं समाः एवं त्वयि नान्यथेतोऽस्त्वि न कर्म लिप्यते नरे असूर्जा नाम ते लोका अंधे न तमसावृताः तांस्ते प्रेत्यापि गच्छन्ति जे के चात्महनो जनाः अनेजदेकं मनसो जवीयो नैनद्येवा आप्नुवन् पूर्वमरे सत तद्धावतोऽन्यानत्येति तिष्ठत्तस्मिन्नपो मातरिस्वादधाति तदेजति तन्नेजति तद्दूरे तद्वन्तिके तदन्तरस्य सर्वस्य तदुसर्वस्यास्य बाह्यतः जस्तु सर्वाणि भूतान्यात्मन्ने वानुपश्यति सर्वभूते खुचात्मानन्ततो न विचिकित्सति जस्मिन् सर्वाणि भूतान्यात्मैवाभुद्विजानतः तत्र को मोहः कः शोक एकत्वमनुपश्यतः सपर्जगाच्छुक्रमकायमब्रणमस्ना वीरगुं शुद्धमपापविद्धं कवेर्मणि पीपरिभूः स्वयंभूर्जाथा तथ्योतोऽर्थ्यान् व्यदधाच्छास्वतीभ्यः समाभ्यः अन्धान्तमः प्रविशन्ति जे सम्भूतिमुपासते ततो भूय इव ते तमोज उशम्भूत्या गुङ्रताः अन्यदेवाहुः सम्भवादन्यदाहुरसम्भवात् इति शुश्रुमधीराणां जेनस्तद्विच चक्षिरे साम्भूतिञ्च विनाशाञ्च जस्तद्वेदो भयगुं सह विनाशेन मृत्युं तीर्त्वा साम्भूत्यामृतमश्नुते अन्धान्तमः प्रविशन्ति जे विद्यामुपासते ततो भूय इव ते तमोज उविद्याया गुङ्रताः अन्यदेवाहुर्विद्याया अन्यदाहुरविद्यायाः इति शुश्रुमधीराणां जेनस्तद्विच चक्षिरे विद्याञ्च विद्याञ्च जस्तद्वेदो भयगुं सह अविद्यया मृत्युं तीर्त्वा विद्यया मृतमश्नुते वायुरनिलममृतमथेदं भस्मान्तगुं शरीरम् ॐ क्रतोस्मर क्लिवेश्मर कृतगुस्मर अग्नेनाय सुपथाराये अस्मान् विश्वानि देवव्ययुना निविद्वान् जुयो दध्यस्मज्जुहुराणमेनो भूयिष्ठान्ते नम उक्तिं विधेम हिरण्मयेन पात्रेण सत्यस्यापि हितं मुखम्
जो सावादित ये पुरुखः सो सावहम् मा ओम मा खम ब्रह्मा हरे ओम मा ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ओम शांति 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 ही।